कल्याणवृष्टिस्तवः by Sri Adi Shankaracharya. कल्याणवृष्टिभिरिवामृतपूरिताभिः लक्ष्मी स्वयं वरणमङ्गलदीपिकाभिः सेवाभिरम्भ तव पादसरोजमूले नाकारि किं मनसि भाग्यवतां जनानाम् एतावदेव जननी स्पृहणीयमास्ते त्वद्वन्दनेषु सलिलस्थगिते च नेत्रे साम्निध्यमुद्यदरुणायुतसोदरस्य त्वद्विग्रहस्य परया सुदया प्लुतस्य ईशत्वनाम कलुषा कतिवान सन्ति ब्रह्मादय प्रतिभवं प्रलयाभिभूताः एकः स एव जननी स्थिरसिद्धिरास्ते यः पादयोस्तव सकृत् प्रणतिं करोति लब्ध्वा सकृत् त्रिपुरसुन्दरितावकीनम् कारुण्यकन्दलितकान्तिभरं कटाक्षम् कन्दर्पकोटिसुभगास्त्वयि भक्तिभाजः सम्मोहयन्ति तरुणीर्भुवनत्रयेऽपि ह्रीङ्कारमेव तव नाम गृह्णन्ति वेदा मातस्त्रिकोणनिलये त्रिपुरे त्रिनेत्रे त्वत्संस्मृतौ यमभटाभिभवं विहाय दीव्यन्ति नन्दनवने सह लोकपालैः हन्तु पुरामधिकलं परिपीयमानः क्रूर कथं न भविता गरलस्य वेगः नाश्वासनाय यदि मातरिदं तवार्धम् देहस्य सश्वदममृताप्लुतशीतलस्य सर्वज्ञतां सदसि वाक्पटुतां प्रसूते देवे त्वदङ्घ्रिसरसीरुहयो प्रणामः किं च स्फुरन्मकुटम् उज्ज्वलमातपत्रम् द्वे चामरे च महतीं वसुधां ददाति सर्वज्ञतां सदसि वाक्पटुतां प्रसूते देवे त्वदङ्घ्रिसरसीरुहयो प्रणामः किं च स्फुरन्मकुटम् उज्ज्वलमातपत्रम् द्वे चामरे च महतीं वसुधां ददाति कल्पद्रुमौरभिमतप्रतिपादनेषु कारुण्यवारिधिभिरम्भ कटाक्षैः आलोकय त्रिपुरसुन्दरिमामनाथम् त्वय्येव भक्तिभरितं त्वयि बद्धतृष्णम् हन्ते तरेष्वपि मनांसि निधाय चान्ये भक्तिं वहन्ति किल पामरदैवतेषु त्वामेव देवि मनसा समनुस्मरामि त्वामेव नौमि शरणं जननि
त्वमेव। लक्ष्येषु सत्स्वपि कटाक्षनिरीक्षणानाम् आलोकय त्रिपुरसुन्दरि मां कदाचित्। नूनं मया तु सदृश करुणैकपात्रम् जातो जनिष्यति जनो न च जायते वा। ह्रीं ह्रीमिति प्रतिदिनं जपतां तवाख्यां किं नाम दुर्लभमिह त्रिपुराधिवासे। माला किरीटमदवारणमाननीया तान् सेवते वसुमती स्वयमेव लक्ष्मीः। सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदाननिरतानि सरोरुहाक्षी। त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु नान्यम्। कल्पोपसंहृतिषु कल्पितताण्डवस्य देवस्य खण्डपरशो परभैरवस्य पाशाङ्कुशैक्षवशरासनपुष्पबाणा सा साक्षिणी विजयते तव मूर्तिरेका। लग्नं सदा भवतु मातरिदं तवार्धं तेज परं बहुलकुङ्कुमपङ्कशोणम्। भास्वत्किरीटममृतां शुकलावतंसं मध्ये त्रिकोणनिलयं परमामृतार्द्रम्। ह्रीङ्कारमेव तव नाम तदेव रूपम् त्वन्नाम दुर्लभमिह त्रिपुरे गृह्णन्ति। त्वत्तेजसा परिणतं वियदादिभूतम् सौख्यं तनोति सरसीरुहसंभवादेः। ह्रीङ्कारात्रयसम्पुटेन महता मन्त्रेण सन्दीपितं स्तोत्रं यः प्रतिवासरं तव पुरो मातर्जपेन्मन्त्रवेत् तस्य क्षोणिभुजो भवन्ति वशगा लक्ष्मीश्चिरस्थायिनी वाणी निर्मलसूक्तिभारभरिता जागर्ति दीर्घं वयः।